स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। प्रधानमन्त्रिणं नरेन्द्रमोदिनम् अद्य मिलेत् यूरोपीयायोगस्य अध्यक्षा उर्सुला वॉन डेर् लियन् इत्येषा। व्यापारनिवेशोर्जा क्षेत्रेषु द्विपक्षीयसहयोगसमेधने भवेत् विचारः। तावत् मुक्तव्यापारसन्धिमालक्ष्य अपि द्वयोः भवेत् चर्चा। दिल्ली विधानसभायाम् अद्य मुख्यमन्त्रिपदासीना उपस्थापयेत् स्वास्थ्यसेवा सम्बद्धं सीएजी इति प्रतिवेदनम्। स्वास्थ्यसेवानां गुणवत्तायाः अथ प्राशासनिकचिकित्सालयानां कार्यप्रणालीमालक्ष्य गभीरः प्रश्नः। नेपालदेशे गतरात्रौ 5.5 तीव्रतायुतः भूकम्पः। बिहारराज्यस्य दरभंगा समस्तीपुर सारणस्थलानि समेत्य तन्निकटक्षेत्रेषु अपि समनुभूतं गतः भूकम्पः। बांग्लादेशे अद्य नाहिद इस्लाम इत्येषः कुर्यात् नूतनस्य राजनीतिकदलस्य घोषणाम्। बांग्लादेशस्य आकाङ्क्षाः प्रपूरयिष्यति इति अस्ति तदीयः सङ्कल्पः। चैंपियंस ट्रॉफी इत्येतस्यां क्रिकेट प्रतियोगितायाम् अफगानिस्तान ऑस्ट्रेलिया दलयोः मध्ये अद्य रोमाञ्चकस्पर्धा। विजेतृदलम् उपान्त्यचक्रे क्रीडितुं प्राप्स्यति स्थानम्। द्विदिनात्मिकीं यात्राम् उद्दिश्य भारतम् आगता यूरोपीयायोगस्य अध्यक्षा उर्सुला वॉन डेर् लेयन् इत्येषा अद्य प्रधानमन्त्रिणं नरेन्द्रमोदिनं सम्मिलेत्। अत्रान्तरे द्वयोः मध्ये व्यापारनिवेशोर्जा क्षेत्रेषु द्विपक्षीयसहयोगसमेधने चर्चा भवेत्। एतदतिरिच्य मुक्तव्यापारसन्धिविषयमधिकृत्य अपि चर्चा समाचरेत्। अवधेयं यत् लेयन् इत्येषा त्रिवर्षावधौ एतत् तृतीयवारं भारतं समायाति। तावत् विदेशमन्त्री आशां प्रकटितवान् यत् प्रधानमन्त्रिणा मोदिना समं रक्षा-सुरक्षा-सहयोगसमेधनम् उद्दिश्य विस्तृतचर्चा समाचरेत्। पक्षद्वयमपि सूचना-सुरक्षासन्धिं सुदृढयितुं प्रयत्नरतमस्ति इति। प्रधानमन्त्री नरेन्द्र मोदी दिल्लीस्थिते सुन्दर नर्सरी इत्येतस्मिन् स्थले आयोजिते सूफी इति सङ्गीतमहोत्सवे जहान ए खुसरो इत्येतस्मिन् सहभागं कुर्यात्। अयं महोत्सवः अद्य प्रभृति मार्च मासस्य 2 दिनाङ्कं यावत् प्रवर्तेत। एतस्मिन् च विश्वस्य विभिन्नभागेभ्यः समागताः कलाकाराः, सूफी सङ्गीतकाराः, कवयः, नृत्यकाराः च प्रस्तुतिं कुर्युः। प्रसिद्धेन चलच्चित्रनिर्मात्रा मुज़फ्फर अली इत्येतेन 2001 वर्षे एषः महोत्सवः समारब्धः आसीत्। ऐषमः च एतस्य सङ्गीतमहोत्सवस्य 25तमं संस्करणम् आयोज्यमानमस्ति। प्रधानमन्त्री नरेन्द्र मोदी तत्र विशिष्टापणसङ्कुलस्य निरीक्षणमपि कुर्यात्, यत्र एकः जनपदः एकः उत्पादः इत्येतस्याः योजनायाः अन्तर्गतं हस्तशिल्पसम्बद्धानाम् उत्पादानां प्रदर्शनमपि स्यात्। प्रधानमन्त्रिणः नरेन्द्रमोदिनः अध्यक्षतायाम् आयुषक्षेत्रस्य एकम् उच्चस्तरीयम् उपवेशनं समाचरितं गतम्। अत्रान्तरे केन्द्रीय स्वास्थ्यमंत्री जेपी नड्डा, आयुषमंत्री प्रतापराव जाधवः अथ अन्ये वरिष्ठाः प्राशासनिकाधिकारिणः उपस्थिताः अभवन्। प्रधानमन्त्री नरेन्द्र मोदी पारम्परिकचिकित्सा, योग, प्राकृतिकचिकित्सा प्रक्रियां च सुदृढयितुं बलं प्रदत्तवान्। अत्र उपवेशने आयुषक्षेत्रस्य वैश्विकस्तरे जायमानः तीव्रगत्या विस्तारः अपि रेखाङ्कितं गतः इति। ऐषमः महाकुंभस्य औपचारिकं समापनं सञ्जातम्। तावत् प्रधानमन्त्री नरेन्द्र मोदी प्रयागराजे सम्पन्नतां गतं महाकुंभम् आलक्ष्य एकं लेखं प्रकाशितवान्। अथ एतत् भव्यायोजनं युगपरिवर्तकं सङ्केतं प्रतिपादितवान्। प्रधानमन्त्री कथितवान् यत् एतेन आयोजनेन भारतस्य विकासयात्रायाः नवाध्यायगतः सन्देशः प्रदत्तः। अथ एषः सन्देशः विकसितभारतस्य अस्ति। एतत् भव्यम् आयोजनं प्रधानमन्त्रिणा एकतायाः महाकुम्भत्वेन प्रतिपादितम्। उक्तं च यत् समाजस्य प्रत्येकमपि वर्गः, विभिन्नक्षेत्रस्थाः जनाः एतस्मिन् महाकुम्भे एकत्वं प्राप्तवन्तः।
सममेव प्रधानमन्त्री स्वीये लेखे यूनाम् अपि उल्लेखं कृतवान्। उक्तवान् यत् युवानः संस्कारसंस्कृतिवाहकाः सन्ति। योगिनः नेतृत्वे शासनं प्रशासनं जनता च सम्मिल्य एकतायाः महाकुम्भं सफलम् अकुर्वन्। केन्द्रं स्यात् राज्यं वा अत्र न कोऽपि शासकः आसीत् नैव प्रशासकः। प्रत्येकमपि जनः केवलं श्रद्धाभावेन सम्भृतः केवलं सेवकः एव आसीत् इति। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः गुजरात यात्रा रता अस्ति। अद्य तदीय गुजरात यात्रायाः तृतीयं दिनमस्ति। तावत् राष्ट्रपतिवर्या तत्र गान्धीनगरे राष्ट्रीय फॉरेंसिक विज्ञान विश्वविद्यालयस्य तृतीय दीक्षान्तसमारोहे सहभागितां समाचरेत्। ततः परं राष्ट्रपतिः भुजस्थले स्थापितस्य स्मृतिभवन भूकम्पस्मारकस्य निरीक्षणं कुर्यात्। तत्रैव राष्ट्रपतिः श्वः अर्थात् मार्च मासस्य प्रथमे दिनाङ्के यूनेस्को विश्वरिक्तस्थलस्य धोलावीरा इत्येतस्य यात्रां कुर्यात्। अवधेयं यत् निजयात्रायाः द्वितीये दिने राष्ट्रपतिः अहमदाबादे आयोजितम् एकं दीक्षान्तसमारोहमपि समबोधयत्। देशः अद्य राष्ट्रियविज्ञानदिवसम् आचरेत्। प्रतिवर्षं फेब्रुवरी मासस्य 28तमे दिनाङ्के महावैज्ञानिकस्य CV रामन् वर्यस्य सम्मानने अयं दिवसः सोत्साहम् आचर्यते। एषः दिवसः विज्ञानक्षेत्रे भारतस्य योगदानम् अथ वैज्ञानिकदृष्टिकोणं च संवर्धयितुं समर्पितमस्ति। ऐषमः राष्ट्रियविज्ञानदिवसस्य विषयः अस्ति विज्ञाननवाचारयोः युवशक्तेः शक्तीकरणम् इति। एतेन हि युवानः विज्ञानम् अथ नवाचारं प्रति प्रेरिताः सन्तः भविष्ये वैज्ञानिकत्वेन सज्जीभवितुं सिद्धाः भवेयुः इति। दिल्ल्याः उपराज्यपालेन विनयकुमार सक्सेना इत्यनेन बृहस्पतिवासरे दिल्ल्यां प्रभूतं प्राशासनिकपरिवर्तनं कृतम्। उपराज्यपालः अनेकेषां भारतीयप्राशासनिकसेवाधिकारिणां स्थानान्तरणेन समं नवनियुक्तिः अपि कृतवान्। तत्रैव मुख्यमन्त्रिकार्यालये अपि बृहत्स्तरे परिवर्तनानि जातानि। 2017 भारतीयप्राशासनिकसेवाधिकारी अजीमुल हक इत्यसौ दिल्ली वक्फ बोर्ड इत्यस्य कार्यपालकाधिकारी रूपेण नियुक्तः अस्ति। 2018 भारतीयप्राशासनिकसेवाधिकारिणी डॉक्टर मधुरानी टेवटिया इत्येषा मुख्यमन्त्रिणः सचिवपदे नियुक्ता अस्ति। तत्रैव 2019 भारतीयप्राशासनिकसेवाधिकारी सन्दीपकुमारसिंहः मुख्यमन्त्रिणः विशेषसचिवत्वेन दायित्वं सम्भालयेत्। एतस्यैव सहकर्मी अर्थात् 2019 भारतीयप्राशासनिकसेवाधिकारी रविझाः आबकारी इति मध्यविभागीयात् आयुक्तपदात् अपसार्य मुख्यमन्त्रिणः विशेषसचिवत्वेन स्थापितः अस्ति। तत्रैव 2014 भारतीयप्राशासनिकसेवाधिकारी सचिन राणा इत्यसौ राज्यस्य अतिरिक्त मुख्यनिर्वाचनाधिकारित्वेन भवेत्। सहैव दिल्ली जलमण्डलस्य प्राशासनिकसदस्यत्वेन अपि असौ अतिरिक्तकार्यभारं सम्भालयेत् इति। यूनिवर्सिटी ऑफ कैम्ब्रिज बिजनेस स्कूल इत्यत्र नवाचार विभागस्य अध्यक्षः प्रोफेसर कार्लोस मोन्टेज इत्यसौ भारतयात्रायामस्ति। एतस्मिन् अवधौ असौ दिल्ल्यां UPI इति भारतीयाम् आङ्किकीयक्रान्तिस्वरूपां तन्त्रांशगतधनाहरणप्रक्रियां प्रत्यक्षतया अनुभूतवान्। सहैव कार्लोस इत्येतस्मै विगतेषु वर्षेषु बृहत्स्तरे या हि धनाहरणसम्बद्धा प्रक्रिया भारते प्रवर्तमाना अस्ति तस्याः विवरणमपि कृतं गतम्। असौ उक्तवान् यत् भारतस्य UPI इति तन्त्रांशगता धनाहरणप्रणालिः नागरिकाधृता अस्ति, येन अहम् अत्यन्तं प्रभावितः अस्मि इति। I have been studying UPI and rapid payment systems for some time, so I think what impresses me is that the constant evolution, the fact that all these services are focused on making the technology more friendly, the importance of UPI and all these technologies that focus on citizens, is that the fact that the people that are working on these technologies make sure that it can be used by any citizen in India.
योगदा सत्संग सोसाइटी ऑफ इंडिया इत्येतस्याः संस्थायाः अध्यक्षः अथ प्रमुखः आध्यात्मिकः स्वामी चिदानन्दगिरिवर्यः गुरुवासरे नोएडास्थिते आश्रमे एकं सार्वजनिकं सत्सङ्गकार्यक्रमं सम्बोधितवान्। असौ प्रवचनक्रमे उक्तवान् यत् अस्मासु प्रत्येकमपि जने अनन्तसम्भावनानां भण्डारः भवति, यः साकारः भवितुं प्रतीक्षारतः भवति। एतस्मिन्नेव क्रमे स्वामिवर्यः ध्यानविषयस्य माहात्म्यं ख्यापितवान्। असौ उक्तवान् यत् ध्यानं तादृशी कुञ्चिका अस्ति या अस्माकम् अन्तःकरणेषु विद्यमानम् अमूल्यनिधिं प्रकाशयति, उद्घाटयति वा। एतः पूर्वं च योगदा सत्संग सोसाइटी ऑफ इंडिया इत्यस्य महासचिवः स्वामी ईश्वरानन्दवर्यः संसूचितवान् यत् सत्सङ्गकार्यक्रमे योगदा संस्थायाः भक्तान् अथ आध्यात्मिकजिज्ञासून् समेत्य प्रायः 1700 जनाः कार्यक्रमे सहभागम् अकुर्वन्। असौ सूचितवान् यत् स्वामी परमहंस योगानन्दवर्यः क्रियायोगपरम्परायाः अन्तर्गतं योगदा आश्रमं संस्थापितवान् आसीत्, यत्र ध्यानेन सह श्वासप्रक्रियायाः महात्म्यं भवति। ये जो संस्था है योगदा सत्संग सोसाइटी ऑफ इंडिया, इसके गुरुदेव और संस्थापक हैं श्री श्री परमहंस योगानंद जी, जिन्होंने जो सुविख्यात क्लासिक है, वर्ल्ड क्लासिक ऑटोबायोग्राफी ऑफ योगी, उसके लेखक हैं और उनके द्वारा प्रतिपादित मार्ग है क्रिया योग मार्ग। ये जो क्रिया योग मार्ग है ये पतंजलि महर्षि के अष्टांग योग पर आधारित है, जिसमें ध्यान, विशेष रूप से क्रिया योग पर आधारित ध्यान जो है इसकी नींव है, इसका आधार है। दिल्ली विधानसभायाम् अद्य मुख्यमन्त्रिपदासीना रेखा गुप्ता स्वास्थ्य सेवाभिः सम्बद्धं क्यागिति प्रतिवेदनम् उपस्थापयेत्। इतः पूर्वं मद्यनीतिप्रकरणे एतत् प्रतिवेदनम् उपस्थापितं गतमासीत्। एतस्मिन् प्रतिवेदने स्वास्थ्यसेवानां गुणवत्ताम् अथ प्राशासनिकचिकित्सालयानां कार्यप्रणालीमालक्ष्य गभीरप्रश्नाः सन्ति इति। बांग्लादेशे शेख हसीना इत्येतस्याः प्रशासनस्य अपाकरणे महत्वपूर्णां भूमिकां निभालितवान् नाहिद इस्लाम इत्येषः अद्य ढाकानगरे नूतनस्य राजनीतिकदलस्य घोषणां कुर्यात्। तावत् छात्रनेता नाहिद इस्लामः प्रमुखपरामर्शकपदात् त्यागपत्रं प्रदत्तवान्, अथ असौ नवराजनीतिकदलस्य संयोजकः भवेत् इति सम्भाव्यते। अवधेयं यत् जातीयनागरिकसमितेः मुख्यायोजकः सरजिस आलम इत्येषः सोमवासरे ढाकानगरे आयोजिते एकस्मिन् संवाददातृसम्मेलने उक्तघोषणां प्रकाशितवान् आसीत्। तावत् नवदलस्य संघटने जातीयनागरिकसमितेः प्रवक्त्री सामन्ता शर्मीन इत्येषा उक्तवती यत् वयं तादृशस्य बांग्लादेशस्य निर्माणं कामयामहे, यः हि दक्षिणैशिया क्षेत्रे आधुनिकः महत्त्वपूर्णः च देशः स्यात्, यः हि खलु जगज्जनान् अथ नवविचारान् संयोजयेत् इति। एतत् हि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन् मङ्गलं भूयात्।